अस्तु। सर्वेभ्यो नमस्कारः। अत्र तु सुप्रभातम्, अत्र तु शुभमध्याह्नं, तत्र शुभमध्याह्नं, शुभसन्ध्या सर्वेभ्यो शुभसन्ध्या। अस्माकं कथापठन वर्गे सर्वेषां प्रति आह्वानं व्याहरामि। क्षम्यताम्। प्रप्रथमं वन्दे मातरं गीत्वा अग्रे गच्छामः। प्रप्रथममहं वन्दे मातरं गायामि। वन्दे मातरम्, वन्दे मातरम्, सुजला सुफला मलयज शीतला सस्यश्यामला मातरम् वन्दे मातरम् शुभ्रज्योत्स्ना पुलकितयामिनी पुल्लकुसुमित द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरम् वन्दे मातरम् वन्दे मातरम्। अस्तु, धन्यवादः। इदानीम् अस्माकं वेङ्कटनारायणमहोदयम् आह्वयामि। महोदय आगच्छन्तु, कृपया अस्माकं गणपतिगणानां त्वा इत्यादि प्रार्थनाश्लोकान् पठन्तु। Meditation for a minute. वेङ्कटनारायणमहोदय। Meditation for a minute. आम्, अस्तु, धन्यवादः। Omkaram. ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्यवतु। ॐ श्री महासरस्वत्यै नमः। गुरुरेव गतिर्गुरुरेव भजे गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मां पाहि गुरो। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं
सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ओम शांति शांति शांतिः। मातृदेवो भव पितृदेवो भव आचार्य देवो भव अतिथिदेवो भव। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। हरिः ओम। प्रभाकर महोदय, वदतु महोदय। कथायाः पूर्वम् अहं किञ्चित् प्रस्तोतुं शक्नुयां वा? आं सम्यक् भवति। दश निमिषं 15 निमिषं। भगवान् एव मया साकं किञ्चित् सहकरोतु कृपया। पिपासा इति शब्दः श्रुतः किल? पिपासा इति पिपासा, आं श्रुतवान्। श्रुतो वा शब्दः अयं? श्रुतवान्। तादृशपदानि द्वित्राणि वदतु कृपया भवान्। पिपासा इति एकं पदम्, अनन्तरं पिपासा, जिज्ञासा। जिज्ञासा, उत्तमं। जिज्ञासा, बुभुक्षा, अनन्तरं विविदिषा। विविदिषा वदन्तु भोः। विविदिषा, बुभुक्षा, विविदिषा। जिगीषा। जिगीषा, जिज्ञासा, जिगीषा इति अन्यत् पदं। जिगीषा इति ईप्सा, ईप्सा, जिगमिषा, ईप्सा। किञ्चित् अर्थं जानन्ति किल भोः? जिज्ञासा इत्येतत् ज्ञातुमिच्छति। उत्तमं। ज्ञातुमिच्छा, इच्छा, जिज्ञासा, जिज्ञासा, गन्तुमिच्छा, जिगमिषा, गन्तुमिच्छा, जगमिषा, उत्तमं। जेतुमिच्छा, जिगीषा, जेतुमिच्छा, जिगीषा, आप्तुमिच्छा, जीप्ता, ईप्सा, आप्तुमिच्छा। ईप्सा इत्येतत् किञ्चित् भिन्नम् अस्ति कृत्वा यावत् शक्ति सर्वेषां सौकर्याय सदृशानि पदानि स्वीकुर्मः। ओके ओके चेत् अस्तु इति वदन्तु, एवं भवतु इति भोक्तुमिच्छा, बुभुक्षा, पातुम् इच्छा, पिपासा। भवतु। शृण्वन्तु, यदा अस्माकं प्रभाकर महोदय वदन्ति ओके इति न वदन्तु। एवं भवतु, अस्तु, इदमस्तु, एवं वदन्तु। अस्तु महोदय। आम्, अथवा इदमस्तु, ओम् इति वदन्तु। अत्र पश्यन्तु, ज्ञातुमिच्छा, जिज्ञासा इति उक्तवती किल? आं महोदय। इदानीम् अहं वदामि ज्ञातुम् इच्छति। श्रुतं वा कदापि? उत्तमम् उत्तमम् उत्तमं। ज्ञातुम् इच्छति, जिज्ञासति। एवम् इतररूपाण्यपि वदतु। जिगीषा इति स्वीकृतं, बुभुक्षा। जिज्ञासुः महोदय। ज्ञातुम् इच्छुः, जिज्ञासुः। अहम् इच्छुः पृष्टवान् वा? ज्ञातुम् इच्छति चेत् भवती सम्यक् उक्तवती, पुनः जिज्ञासुः इति उकारान्तत्वेन किमर्थं गच्छति? किञ्चित् अवधानमत्र भवति। अहं किं पृष्टवान्? ज्ञातुम् इच्छा, जिज्ञासा इति सम्यक् उक्तवन्तः। इदानीं ज्ञातुम् इच्छति चेत् किमुक्तवती भवती? जिज्ञासति। तर्हि पुनः जिज्ञासुः इदवा बुभुक्षति, बुभुक्षति, बुभुक्षति। वदतु वदतु, विग्रहवाक्यमपि वदतु। भोक्तुम् इच्छति, बुभुक्षति। भोक्तुम् इच्छति इति वदतु प्रथमं। भोक्तुम् इच्छति, बुभुक्षति। अनन्तरं गन्तुम् इच्छति, जिगमिषति।
మోక్షమిచ్చా ముముక్ష మోక్షం ఇచ్చతి ముముక్షతి उत्तमम् इदानीम् उत्तमपुरुष एकवचने वदन्तु उत्तमपुरुष एकवचने అహం ముముక్షా ఇచ్చామి ముముక్షామి అహం ముముక్షామి अनन्तरं पातुम् इच्छामि అహం పాతుం ఇచ్చామి పిపసి పిపాసామి అహం పిపాసామి పిపాసామి अनन्तरं గంతుం అహం ఇచ్చామి బుభుక్షామి జిగమిషామి भवतु एवं रूपाणि साधयितुम् अथवा वक्तुं शक्नुवन्ति किल आं महोदय ఆం మహోదయ इदानीं वदतु इदानीं भोक्तुम् इष्टवान् भोक्तुम् इष्टवान् अथवा गन्तुम् इष्टवान् गन्तुम् इष्टवान् भोक्तुम् इष्टवान् జిగమిషవాన్ మహోదయ बुभुक्षवान् జిగమిషవాన్ మహోదయ गन्तुम् इच्छवान् भवतु गन्तुम् इच्छा इत्यादि किम् उक्तवन्तः जगमीषा इति तावत्पर्यन्तम् उक्तवन्तः किल आं महोदय जगमिषा अनन्तरं तवतु परिचयं वदन्तु गतवान् इतिवत् गतवान् इतिवत् जगमिष జిగమిషవాన్ जिगमिषवान् जिगमिषवती शृणोतु परं जगमिषितवान् జిగమిషితవాన్ जगमिष अनन्तरम् इतवान् इति प्रत्ययस्य योजनं कल्पनीयं जगमिषितवान् पठितवान् जिगमिषितवती उत्तमं महोदयाः अतीव श्रद्धया शृण्वन्ति वदन्ति पश्यन्तु तेषां जिज्ञासां पश्यन्तु अस्तु महोदय एवं जिज्ञासा प्रभाकर महोदयानाम् अस्ति तर्हि किं वदामः धनमस्ति इति धनवान् वदामः जिज्ञासा अस्ति जिज्ञासावान् जिज्ञासावान् जिज्ञासावती इदानीम् इष्टवती इति वदतु ज्ञातुम् अहं गन्तुम् इष्टवती गन्तुम् इष्टवती జిగమిషవతి जिगमिषामि जगमिष अनन्तरम् इतवती इति किल वक्तव्यं जिगमिषवती जिगमिषितवान् पुंलिङ्गे भवति జిగమిషితవతి जिगमिषितवती नाम किञ्चित् भवन्तः किं कुर्वन्ति शारदा भगिनी अपि सम्यक् वदति संस्कृतवाक्यानि परं किमर्थं वा सा शीघ्रं वक्तव्यमिति बुद्धिं स्थापयति अतः आ ऊ इति वदति प्रभाकरशर्माणः तथा न वदन्ति अन्यथा न चिन्तयन्तु शारदा भगिनी किञ्चित् शनैः मन्दं वदतु चिन्ता नास्ति अस्ति वा भगिनी हरि ओम् अस्तु अग्रे गच्छतु महोदय भवतु एतादृशानि किञ्चित् पदानि निर्मातुं वा अथवा साधयितुं वा किञ्चित् यत्नं कुर्वन्तु अनन्तरम् एतत् सन्प्रचयान्तः इति उच्यते किल कः प्रचयः सन्प्रचयः इच्छार्थे भवति इच्छा गन्तुम् इच्छा पठितुम् इच्छा एवं ज्ञातवन्तः किल अस्मात् जगमिषा इति सकारान्तः नाम सन्प्रचयान्तरूपम् एतस्मात् लट् रूपाणि वक्तुं शक्नुवन्ति लिट् रूपाणि सर्वलकारेषु रूपाणि त्रिषु वचनेषु त्रिषु पुरुषेषु च वक्तुं शक्नुवन्ति एवं तव्यत्परिचयं योजयित्वा अनिर्पच्यं सर्वाण्यपि एकवारं पश्यन्तु अनन्तरं वागर्थाव सम्पृक्तः श्लोकः प्रायः सर्वैः सर्वे श्रुतः किल वदतु शारदा माते वा अथवा माता वा अथवा कोऽपि वागर्थाव सम्पृक्तौ इति श्लोकम् वागर्थाविव सम्पृक्तौ वागर्थप्रतिपद्यये जगतः पितरौ वन्दे पार्वती परमेश्वरौ उत्तमं वागर्थाविव सम्पृक्तौ योजयन्तु वागर्धाविव सम्पृक्तौ तत्र सन्धिः कोऽपि नास्ति किल अस्ति वा सन्धिः कोऽपि वागर्धाविव इति अनन्तरम् अकारः अस्ति अनन्तरं सम्पृक्तौ इति सन्धिः कोऽपि अस्ति वा तत्र सन्धिः नास्ति वागर्धाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ
वन्दे जगतः पितरौ तत्र सन्धिः अस्ति। अतः जगतः पितरौ अथवा जगतः पितरौ इत्यपि द्विधापि सन्धिरूपमेव वक्तुं शक्नुवन्ति। जगतः पितरौ अनन्तरं वन्दे इति विरामं पार्वती परमेश्वरौ। श्लोकः ज्ञातः सर्वैरपि प्रायः किल। इदानीं किञ्चित् विग्रहवाक्यं वक्तुं यत्नं कुर्मः वा। वागर्धौ इत्यस्य विग्रहवाक्यं कथं वदन्ति? वाक् वाक् च च अर्थः च उत्तमं। वाक् च अर्थश्च अर्थः च वागर्धौ इतरेतद्वन्द्व वागर्थौ किल। आं महोदय। अनन्तरं वागर्धौ भवतु अनन्तरं इव शब्दः अस्ति। अनन्तरं वागर्धौ सम्पृक्तौ। अनन्तरं कस्य पदस्य विग्रहवाक्यं वक्तव्यम्? वागर्थप्रतिपत्तये। अनन्तरं भवतु अनन्तरं तत् बृहत्पदम् अनन्तरं माता माता च पितरौ पिता च किञ्चित् शीघ्रं वदन्तु। माता च पिता च पितरौ माता पितरौ माता च पिता च इति वदन्तु पदद्वयमपि। माता च पिता च माता च इति दीर्घः किमर्थम् उच्यते? माता च पिता च किल। इतरे अनन्तरं किं पदमस्ति विग्रहवाक्यस्य कृते? पार्वती परमेश्वरौ वदन्तु परमेश्वरौ। पार्वती च परमेश्वरः पार्वती परमेश्वरौ। उत्तमं। तर्हि श्लोके क्रियापदं किमस्ति? वन्दे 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 इत्येतत् अर्थं जानन्ति। आकाशात् किं भवति नाम पार्वती परमेश्वर इति कर्तृपदं वा कर्मपदं वा? कर्म। तर्हि कर्म चेत् पार्वती च परमेश्वरस्य पार्वती परमेश्वर इति कर्तृरूपम् उक्तवन्तो वा कर्मरूपम् उक्तवन्तो वा? कर्मरूपम् उक्तवन्तः। कर्तृरूपं पार्वती च परमेश्वरस्य पार्वती परमेश्वरो गच्छतः इति वदामः। पार्वती च परमेश्वरस्य इति चेत् कर्तृपदमेव उक्तवन्तः किल। तत्र किम् आवश्यकं? कर्मपदम् आवश्यकम् अस्माकं। पार्वती परमेश्वरं आब्जेक्ट् किल अस्माकम् आवश्यकं। नैव तथा न। पार्वती च परमेश्वरस्य पार्वती परमेश्वरौ तौ इति किञ्चित् द्वितीया इति पदमस्ति किल तत्र योजनीयं। पार्वती च परमेश्वरस्य पार्वती परमेश्वरौ तौ इति योजनेन प्रथमा नास्ति द्वितीया विभक्तिः अस्ति इति कर्मणि प्रयोगः नास्ति। प्रयोगं चेत् वाक्यस्य कर्तृप्रयोग कर्तृ सर्वत्रापि अहं वन्दे चेत् कर्मणि प्रयोगो वा नाम पदं कर्मपदम् आवश्यकं। पार्वती परमेश्वर इति प्रथमा विभक्तिः नास्ति द्वितीया विभक्तिः किल अस्माकम् आवश्यकं। कर्मरूपेण वदामः। आम् पार्वती परमेश्वरौ उद्दिश्य अहं वन्दे इति किल। अतः पार्वती परमेश्वरो कर्तृपदं नास्ति इति सूचयितुं पार्वती च परमेश्वर च पार्वती परमेश्वरौ तौ इति एकं तच्छब्दस्य योजनं कर्तव्यम्। तत्परिचयं उपयोगं कर्तुम् आवश्यकम्। अन्यथा प्रथमयो भवति। विग्रहवाक्यान्ते तत्परिचयं वक्तुम् आवश्यकं। द्वितीयविभक्ति खलु। आं महोदय। इदानीं भवती वदतु शारदा भगिनी। पार्वती परमेश्वराभ्यां वदतु। पार्वती परमेश्वराभ्यां वदतु। इदानीं विग्रहवाक्यं वदतु। पार्वती च परमेश्वर च पार्वती च परमेश्वरः च पार्वती परमेश्वरौ ताभ्याम्। इदानीं पार्वती परमेश्वरयोः इति वदतु।
पार्वती च परमेश्वरः पार्वती च च दीर्घं न वदन्तु भगिनि कृपया पार्वती च पार्वती इति च किमर्थं दीर्घं वदन्ति पार्वती च परमेश्वरः च परमेश्वरश्च इति सन्धिं कृत्वा वदतु भवत्याः इष्टं परमेश्वरः च इत्यपि वक्तुं शक्नोति परमेश्वरश्च इत्यपि वक्तुं शक्नोति भवती भवतु किं वा भवत्याः सौकर्यमनुसृत्य पार्वती च परमेश्वरः च अनयोः अनयोः किमर्थं पार्वतीपरमेश्वराभ्याम् इति ते वाचितवन्तः पुनः न षष्ठी वदन् तर्हि आभ्याम् एतेभ्यः किमर्थं तथा वदन्ति मल्लिका प्रभाकर महोदय भवन्तः किञ्चित् मार्गदर्शनं भवन्तः प्रथमं वदन्तु अथवा अनन्तरं समयस्य यापनं न भवति शारदा माता सम्यक् रेस्पान्स् ददाति नाम अनयोः इति किं वदति पार्वतीपरमेश्वराभ्येति वाचितवन्तः ते तथा किमुक्तवती भवती तदानीं पार्वती च परमेश्वरस्य पार्वतीपरमेश्वरौ ताभ्याम् इति उक्तवती किल पार्वती परमेश्वराभ्याम् तथैव वदति इदानीमपि पार्वतीपरमेश्वरयोः इत्यत्रापि परमेश्वरयोः पार्वती च परमेश्वरश्च पार्वतीपरमेश्वरौ तयोः इति योजनं करोति ओके तयोः ज्ञातवती वा आम् महोदय आम् इदानीं भवतु किञ्चित् एवं तत्र अपि च तत्र पदं किमस्ति वागर्धः एव सम्पृक्तौ इति पदमस्ति वदतु सम्पृक्तौ इत्यस्यापि भवतु अहं वदामि सम्पृक्ता च सम्पृक्तश्च वदतु सम्पृक्ता च सम्पृक्तौ सम्पृक्तः च प्रथमं स्त्रीलिङ्गशब्दः अनन्तरं पुंलिङ्गशब्दः पार्वती परमेश्वर इत्यत्र प्रथमं स्त्रीलिङ्गशब्दः पार्वती अस्ति अनन्तरं पुंलिङ्गशब्दः परमेश्वरः अस्ति सम्पृक्तौ इत्यपि वक्तव्यम् एकशेषः इति उच्यते सम्पृक्ता च नाम सम्पृक्तौ कौ पार्वती परमेश्वरौ सम्पृक्तौ अतः तत्रापि विग्रहवाक्यं वक्तव्यं सम्पृक्ता च सम्पृक्ता च सम्पृक्तश्च सम्पृक्तश्च सम्पृक्तौ तौ इति पुनः द्वितीयामिति सूचयितुं पुनः तौ इति योजनं कर्तव्यं ज्ञातवती वा सम्पृक्ता च सम्पृक्तौ च तौ सम्पृक्तौ न एकवचनमेव सम्पृक्तौ नाम ईश्वरौ द्वौ सा वा तत्र गुरुजी एकनिमिषं शारदाजी पुनः वदतु सम्पृक्ता च सम्पृक्तश्च तौ सम्पृक्तौ वदतु सम्पृक्तौ तौ पुनः तौ इति योजनं करोतु तौ सम्पृक्ता च सम्पृक्तः च सम्पृक्तौ तौ तौ इति द्वितीया इति ज्ञापयितुं तौ इति पुनः वक्तव्यं ज्ञातवती वा आं महोदय वागर्धप्रतिपत्तिः चिन्ता नास्ति वागर्धयोः प्रतिपत्तिः वागर्धप्रतिपत्तिः तस्य भवतु अनन्तरम् एकसूत्रं वदामि वक्तुं शक्नुयां वा मल्लिका महोदय महोदय गच्छतु सुहृद् दुर्हृद् इति पदद्वयं वदन्तु क्षम्यतां महोदय सुहृद् प्रभाकर महोदय भवन्तः वदन्तु कृपया सुहृद् दकारान्तः सुहृद् अनन्तरं दुर्हृद् सहृद् दुहृद् एतौ उभौ अपि द्वन्द्वसमासे वदन्तु सुहृद् दुर्हृदौ मित्रामित्रयोः नाम मित्रम् इत्येतत् भवन्तः जानन्ति अमित्रम् इत्युक्ते शत्रुः किल आं महोदय मित्र अमित्रयोः अर्थे मित्रार्थे सुहृद् इति पदं निपात्यते महर्षिणा पाणिनिना सुहृद् इत्युक्ते मित्रम् मित्रामित्रयोः वदतु शोभनं हृदयं यस्य वदतु भगिनि शोभनं हृदयं उत्तमम् इत्यर्थः शोभनं हृदयं यस्य सुहृद् नाम मित्रमित्यर्थः मम मित्रम् अमित्रमित्युक्ते दुष्टं हृदयं यस्य दुर्हृद् पदं किल दुष्टं हृदयं यस्य दुर्हृद्
दुहृद् दुरुहृद् नाम अमित्रमित्यर्थः अमित्रं नाम शत्रुः इत्यर्थः ज्ञातवती वा आं महोदय पुनरेकवारं वदति वा भवतु वाक्येन सुहृद् हृदयं यस्य सुहृद् नैव तथा नोक्तवान् अहम् शोभनं हृदयं शोभनं शोभनं हृदयं शोभनं यस्य हृदयं यस्य सुहृद् सः सुहृद् शोभनं नाम शोभनम् इत्युक्ते श्रेष्ठम् इत्यर्थः शोभनं सौन्दर्यम् इत्यर्थः शोभनं शोभनं हृदयं हृदयं यस्य यस्य सः हृदयं यस्य वदतु सः शोभनं हृदयं यस्य सः सुहृद् आम् उत्तमं दुष्टं दुष्टं हृदयं यस्य सः दुहृदयं दुर्हृद् दुहृद् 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 न दुर्हृद् दुर्हृद् दुरुहृद् इदानीं तत् अमित्रार्थे वदतु उक्तवती किल इदानीं स्त्रीलिङ्गे वदतु शोभनं हृदयं यस्याः शोभनं हृदयं यस्याः सा शोभनम् इति न वदतु शोभनम् इत्येव वदतु भकारस्य महाप्राणत्वं किञ्चित् साधयतु शोभनं हृदयं यस्याः हृदयं यस्याः सा यस्याः सा इत्यत्र यस्याः पर्याप्तं यस्याः सा भवतु किं भवति अत्रापि सुहृद्देव भवति सुहृद्देव भवति सुहृद् नाम स्त्रीलिङ्गे भेदः कोऽपि नास्ति एवं दुष्टं हृदयं यस्याः दुष्टं हृदयं यस्याः सा दुर्हृद् अन्ते नाम स्त्रीलिङ्गे पुंलिङ्गे च शब्दे भेदः नास्ति ज्ञातवती वा आं महोदय यदि मित्र नाम मित्रमित्यर्थे अमित्रमित्यर्थे एव सुहृद् दुहृद् इति सः मित्रं नास्ति तस्य हृदयं तु शोभनमस्ति तर्हि किं वक्तव्यं चेत् सुहृदयः वदतु सुहृदयः सुहृदयः इत्युक्ते उत्तमः कश्चन प्रभाकरसदृशमहोदयः मित्रं न भवति करुणा यस्य अस्ति तादृशः पुरुषः ज्ञातवती वा आं महोदय सुहृदयः इत्युक्ते उत्तम शोभनः हृदयः यस्य सः सुहृदयः चेत् कोऽपि उत्तमः पुरुषः सुहृद् इत्युक्ते स्त्री शोभनं हृदयं यस्य सः नाम ज्ञातवन्तः वा मम श्रम एव वाचयन्तु कृपया महोदय पुनः एकवारं वदतु महोदय भवन्तः वक्तुं शक्नुवन्ति एकवारं भवन्तः वदन्तु अहं किञ्चित् वदामि नाम शोभनं हृदयं यस्य सः मित्रं न भवति अस्माकं सः उत्तमहृदयवान् शोभनहृदयवान् भवति तर्हि किं वदामः सुहृदयः सुहृदयः शोभनं हृदयं यस्य सः सुहृदयः इत्येतत् मित्रमिति नास्ति कश्चन हृदयं यस्य सः सुहृदयः कश्चन उत्तमपुरुषः इत्यर्थः दुर्हृदयः एवं दुर्हृदयः चेत् दुष्टं हृदयं यस्य सः दुर्हृदयः चेत् चोरसदृशः भवति कश्चन चोरः तथा कश्चन दुर्जनः ज्ञातवन्तो वा अस्तु शुभम् अनन्तरं कथायाम् एवं चन्दमाम कथां पठामः इति पर्याप्तं वा कथायाः पठनं कुर्मः इति आवश्यकं वा किञ्चित् कथां पठामः तादृशप्रयोगानि अतीव कठिनाः न भवन्ति किल पठनं चन्दमाम कथायाः पठनम् अपेक्ष्य कथां पठामः इत्यपि वक्तुं शक्नुवन्ति किल कथां पठामः कथायाः पठनं दोषः नास्ति कथायाः पठनं कुर्मः इत्यपेक्षया कथां पठामः इदानीं पठन्तु कथां पठन्तु अहं केवलं श्रोता भवामि अस्तु सर्वेभ्यो पुनः स्वागतं नमस्कारः अस्माकं सौभाग्यमस्ति अद्य अस्माकं मध्ये अस्माकं गुरुः चन्द्रशेखरवर्यः अत्र उपस्थितः अस्ति नमस्कारः महोदय प्रणमामि अस्तु वयं
चन्दमामातः प्रथम कथापठनं सम्यक् रूपेण कृतवन्तः। बहु श्रद्धया बहु उत्तमतया वयम् अवगमनं कृत्वा कथापठनं कृतवन्तः। अद्य द्वितीयकथां पठामः। द्वितीयकथा सर्वेषां प्रति सुलभकथा अस्ति। विक्रमबेताळ इति चन्दमामायां प्रमुख उत्तमकथा अभवत्, उत्तमकथा अस्ति। अस्तु, अत्र मनुष्यः सुखः च इति अद्यतन विक्रमबेताळकथा अस्ति। आगच्छन्तु पठामः। कोऽपि सम्यक् रूपेण पठित्वा अत्र आगतवन्तः चेत् कृपया हस्तं उन्नयतु। अत्र उमासुन्दरी महोदये सम्यक् अहं चिन्तयामि भवती सम्यक्तया पठित्वा अत्र आगतवती इति अहं मन्ये। आगच्छन्तु उमासुन्दरी महोदये, आरम्भं करोतु। नमस्कारं महोदय। नमस्कारः। मनुष्यः शुकः च। वेतालः शुकस्य मुखद्वारा पुनः पुनः कथाः शवस्य। वेतालः शवस्य मुखद्वारा पुनः पुनः कथाः कथयति स्म। उमासुन्दरी महोदय एकनिमेषं महोदय, क्षम्यताम्, एकनिमेषं। स्पष्टतया मन्दं मन्दम् उच्चैः पठन्तु। मध्ये मध्ये कोऽपि न वदेयुः। कृपया उमासुन्दरी महोदयं सम्पूर्णपठनम् अभवत्, तदनन्तरमेव वयं किञ्चित् वदामः। अस्तु, कोलाहलं मा भवेत् इति। अस्तु महोदय, करोतु, पठतु महोदय। मनुष्यः शुकः च। वेतालः शवस्य मुखद्वारा पुनः पुनः कथाः कथयति स्म। इदानीं पुनः कथाश्रवण कुतूहलेन इव त्रिविक्रमः पुनः वृक्षस्य समीपं गत्वा तत्र शाखायां लम्बमानं स्कन्धे आरोप्य मौनमुद्रया श्मशानं प्रति गन्तुम् आरब्धवान्। भोः महाराज, अस्मिन् मध्यरात्रसमये मां वहन् भयङ्करं श्मशानं प्रति भवान् गच्छति किल? भवतः कार्यक्लेशः दृष्ट्वा मम हृदयं द्रवति। गृहीतं कार्यं साधनीयम् इति भवतः आग्रहः श्लाघनीयः एव, किन्तु भवतः आग्रहः श्लाघनीयः एव, किन्तु एतत् सर्वं स्वार्थसाधनाय वा परार्थं वा इति सन्देहः मां बाधते। यदि भवत्सदृशस्य कठोर दीक्षितस्य कस्यचित् कृते एव एषः श्रमः गृहीतः अस्ति, तर्हि भवता अतीव जागरूकेण
भवितव्यम् यदि कदाचित् ये साहाय्य स्वीकुर्वन्ति सम्माननस्य स्थानं अपमानम् अपि कुर्वन्ति अस्य उदाहरणरूपेण मानवसदृशस्य शुकस्य कथां वदामि कथाश्रवणेन भवतः गमनक्लेशः न्यूनः भवेत् इति कथां वक्तुम् आरब्धवान् अस्तु अस्तु धन्यवादः महोदय धन्यवादः महोदय अत्र प्रथम पैराग्राफ् इति वदामः तस्य विवरणं कोऽपि कर्तुं शक्यते चेत् कृपया हस्तम् उन्नयतु किञ्चित् पुनरेकवारं वदतु आनन्दमहोदय भवद्वाक्यं कोऽपि महोदय कोऽपि प्रथम पैराग्राफ् इति उक्तवान् आङ्ग्लभाषा भवान् किम् उक्तवान् कोऽपि विवरणं करोतु कर्तुं संक्षेपरूपेण विवरणं करोतु इति प्रथम नाम भवान् सम्यक् वदति परम् एकवारं भवान् किं वदति इति एकवारं यूट्यूब् मध्ये पुनः पश्यतु कोऽपि शक्यते चेत् इति उक्तवान् किल भवान् आम् शक्यते चेत् किं वक्तव्यं कोऽपि इत्येतत् कर्तृपदं किल भोः कोऽपि शक्यते इति नैव भवतु कोऽपि शक्यते इति वक्तुं शक्नुमः वा कः भवतु कोऽपि इत्येतत् कोऽपि शक्नोति चेत् केनापि शक्यते चेत् किल जानाति भवान् किञ्चित् अवधानं ददातु कोऽपि शक्नोति चेत् अथवा केऽपि शक्नुवन्ति चेत् केनापि शक्यते चेत् कयापि शक्यते चेत् अस्तु अस्तु महोदय अवगतं महोदय अस्तु कोऽपि शक्नोति चेत् कृपया आगच्छन्तु हस्तम् उन्नयतु संक्षेप विवरणं ददातु नर्मदा महोदय विवरणं कर्तुं शक्नोति वा क्लिष्टं महोदय प्रयत्नं करोमि स्वल्प किञ्चित् वदामि वदतु चिन्ता नास्ति वदतु इदानीं मनुष्यः शुकः च तथा पात्रधाराः वेतालः शुकः त्रिविक्रमः वेतालः एतत् कथा वेतालः मुखद्वारा कथयति किं त्रिविक्रमः कथयति इदानीं अस्तु धन्यवादः महोदय डॉक्टर शारदा महोदय संक्षेपरूपेण विवरणं डॉक्टर शारदा महोदय हरि ओम् महोदय वक्तुम् इच्छति वा हरि ओम् अस्तु शेषमणि महोदय वक्तुम् इच्छति वा अस्तु चिन्ता नास्ति अत्र प्रप्रथमं कथायाः नाम अस्ति मनुष्यः शुकः च वयं सर्वे
जानन्ति एव बेतालः विक्रमः इति। बेतालः शवस्य अन्तः निवसति। सः श्मशानस्य वृक्षस्य उपरि निवसति। विक्रमः तत्र गत्वा शवं स्वीकृत्य पुनः पुनः श्मशानं प्राप्तयितुं प्रयत्नं करोति। अद्यापि पुनः बेतालः प्रापयितुं प्रयत्नं करोति। बेतालः पुनः विक्रमं नूतनकथां कथयितुम् आरब्धवान्। तत्र एवं वदति, भवान् बहु कष्टं करोति। आम्, भवतः कष्टं दृष्ट्वा मम हृदयं द्रवति। परोपकारविषये भवान् एतत् कार्यं करोति किल? भवतः श्रम निवारणार्थम् अहं किञ्चित् कथा वदामि, शृणोतु इति बेतालः उक्तवान्। अत्र नीति किमस्ति, किं विषयं स्वीकृत्य कथां कथयितुम् इच्छति इति एव अत्र सम्माननस्य नीति अन्ते पश्यामः खलु? आम्, अस्तु महोदय, अस्तु। मनःक्लेशः न्यूनः भवेत् इति कथां वक्तुम् आरब्धवान्। अस्तु। अनन्तरं कोऽपि शक्नोति चेत् कृपया आगच्छन्तु। कथापठनं नर्मदा महोदये। सुदर्शन नामकः कश्चित् धारानगरं वसति स्म। महोदय अत्र स्क्रीन् पश्यति वा? अस्तु महोदय। आम्, अस्तु। सुदर्शन नामक అంటే अहं ट्याब् उद्घाटयामि। उत्तमं महोदय, उत्तमम्, अग्रे गच्छन्तु, पठन्तु। सुदर्शन नामकः कश्चित् धारानगरं वसति स्म। तस्य पत्नी सुन्दरी धारानगरम् इति द्वितीया नास्ति, सप्तमी नगरे धारानगरे तत्र सम्यक् न दर्शयति। धन्यवादः। सम्यक् नास्ति, प्रिण्ट् सम्यक् नास्ति, धारानगरे अस्ति। धारानगरे वसति स्म। तस्य पत्नी सुन्दरी विनयशीला च बुद्धिमन्तः पुत्राः च महती सम्पत्तिरपि आसीत्। तथापि केनचित् अज्ञानकारणेन सः सर्वदा भीतः इव म्लानमुखः दृश्यते स्म। म्लानमुखः दृश्यते स्म। म्लानमुखम् అంటాం కదా తెలుగు. म्लानमुखः दृश्यते स्म। तं संतापयितुं बहवः बहुविध प्रयत्नान् कृतवन्तः। तथापि सः उल्लासं न प्राप्तवान्। अन्ते तस्य ललाट लिखितमेव तथा स्यात् इति सर्वेषां भावना अभवत्। अस्तु, धन्यवादः महोदय। सन्तोषयितुं वा सन्तापयितुं वा भगिनि?
సంతోషయితుం వా సంతాపయితుం వా? సంతోషయితుం. सर्वदा तत्र शकारस्य स्पष्टता नास्ति, अकार एव दृश्यते। संतोष सान्त्वनयुतं संतापयितुं महोदय। संतोषयितुं सम्यक् प्रिण्टिङ्ग् सम्यक् नास्ति महोदये। प्रिण्टिङ्ग् सम्यक् नास्ति। सन्तोषयितुं सन्तापयितुं नास्ति। क्षम्यतां महोदय। सन्तोषयितुं बहवः बहुविधप्रयत्नान् कृतवन्तः। तं सन्तोषयितुं बहवः बहुविधप्रयत्नान् कृतवन्तः, तथापि सः उल्लासं न प्राप्तवान्। अन्ते तस्य ललाटलिखितमेव तथा स्यात् इति सर्वेषां भावना अभवत्। कोऽपि वदतु महोदय, कोऽपि वदतु। भवती उक्तुं शक्नोति वा विवरणम्? सुदर्शन नामकः एकः धारानगरे वसति स्म। तस्य पत्नी सुन्दरी सा विनयशीली च, बुद्धिमन्तः पुत्राः च। सः महान् धनवान् अपि च, सम्पत्तिवान् अपि च। सम्पत्ति अस्तु। तथापि अज्ञानकारणेन सः सर्वदा भीतः इव म्लानमुखः दृश्यते स्म। म्लानमुखः అంటే महोदय, पुनः कथापठनं न आवश्यकम्। अत्र संक्षेपरूपेण विवरणं किमस्ति? अत्र धारानगरम् एकं नगरम् अस्ति। धारानगरे एकः पुरुषः अस्ति। सम्यक्। पुरुषः नाम सुदर्शनः अस्ति। तथैव वक्तुम् आवश्यकं महोदय। सुलभतया वदतु एकवारं वदतु महोदय। सम्भाषणाभ्यासमस्ति, तत्कारणात् स्वल्परूपेण वाक्यरचना करोतु। लघु वाक्येन लघु वाक्यरूपेण सम्भाषणं। अस्तु महोदय, चिन्ता नास्ति। अस्तु महोदय। नर्मदा महोदय शृणोतु। अत्र अहं उमासुन्दरी महोदयम् आह्वयामि। महोदय लघु वाक्यान् उपयोगं कृत्वा अस्य विवरणं कृपया ददातु। आं महोदय। धारानगरे सुदर्शन नामकः एकः पुरुषः अस्ति। तस्य पत्नी सुन्दरी। तस्य बुद्धिमन्तः पुत्रः च आसीत्। सः पुत्राः च आसन्। सः आसन्। सः धनवान् अपि। तथापि धनवान् सः धनवान् अपि। दीर्घं करोतु। धनवान् सः धनवान्। तथापि तस्य अनारोग्यम् अस्ति। तत् अनारोग्यकारणेन सः सन्तोषं न प्राप्तवान्। सः सर्वदा भीतरूपेण वसति स्म। भीतः वसति स्म।
सः सर्वदा भीतरूपेण भीतः वसति वसति स्म, भीतः दृश्यते स्म। सः सर्वदा भीतः दृश्यते स्म। सः सर्वदा भीतः कारणं दृश्यते स्म। न जानीमः, कारणं न जानीमः, अज्ञातकारणमस्ति। तथैव अज्ञातकारणम्। आं महोदय। अस्तु, धन्यवादः। अस्तु, धन्यवादः महोदय। अत्र संक्षेपरूपेण सुदर्शननामकः कश्चित् महानुभावः धनवान् ग्रामे आसीत्। तस्य भीतिः अस्ति। किमर्थं भीतिः? अज्ञानकारणेन। अत्र तस्य भीतिं दृष्ट्वा सर्वे जनाः चिन्तयन्ति तस्य ललाटलिखितम् एव इति चिन्तयित्वा सर्वे तं त्यजन्तः सन्ति इति प्रथमम्। पूर्वं प्रयत्नं कृतवन्तः, सन्तोषं कर्तुं प्रयत्नं कृतवन्तः। अस्तु, प्रयत्नानन्तरम् आम्, अस्तु। संक्षेपरूपेण सुदर्शनः अस्ति, सः भीतः। तस्य भीतिः अस्तु, आम् आम्, अस्तु। अनन्तरम् अग्रे कृपया आगच्छन्तु। कोऽपि पठितुम् इच्छन्ति वा? अनन्तलक्ष्मी महोदय। विजयप्रभं दर्शितवती महोदय। किञ्चित् भवान् जानाति, किञ्च अवधानेन आनन्दमहोदय, एकनिमिषं। विजयमहोदय प्रथमं दर्शितवती ताम्। अस्तु, चिन्ता नास्ति। अत्र चन्द्रशेखरवर्यः कोऽपि किमपि वक्तुम् इच्छन्ति वा महोदय? कोऽपि तदेव नाम कर्तृपदम् एकवचने वदति, कदाचित् भवान् अनन्तरं क्रियापदे बहुवचनं वदति। भवान् जानाति किञ्चित् शनैः वदति, किञ्चित् अवधानम्। अपि च अहम् एकं प्रष्टुम् इच्छामि। भीतः इव इति पदमस्ति किल? कः अर्थः इव इत्यस्य? भीतः इव इति तदेकम्। अपि च अज्ञातविषये किल भोः, कश्चन पुरुषः चेत् अज्ञातपुरुषः इत्येव अर्थः किल? अतः केनचित् अज्ञातकारणेन इति पुनः पुनरुक्तिरेव भवति किल? केनचित् कारणेन इत्युक्ते फॉर some other reason అనే కదండి. కదా ఇంకా అజ్ఞాతార్థేవ కేన इति चित् इति योजयामः किल? पर्लेट्। अस्तु, गच्छन्तु भोः, किञ्चित् अग्रे गच्छन्तु। विजयलक्ष्मी महोदय वा? विजयानन्दगौड। आम्, विद्या नादिग्। विद्या। हरि ओम् महोदय। हरिः ओम्। एवं पठामि वा? पठतु महोदय, पठतु। एवं सति एकदा एकं पञ्जरं गृहीत्वा कश्चित् मनुष्यः सुदर्शनस्य समीपम् आगतवान्। एवं सति एकदा एकं पञ्जरं गृहीत्वा कश्चित् मनुष्यः सुदर्शनस्य समीपम् आगतवान्। पञ्जरे मनोहरः एकः शुकः आसीत्। सः मनुष्यः सुदर्शनं प्रति उक्तवान्, स्वामिन्, भवतः विषयं श्रुत्वा आगतवान् अस्मि। एषः अपूर्वः वाक्चतुरः शुकः, एतादृशः अन्यत्र कुत्रापि न लभ्यते। एषः रम्याः कथाः वदति, येन भवतः मनः उल्लासं प्राप्नोति। एतस्य मूल्यं 100 दीनारः। दीनाराः। दीर्घं नास्ति अत्र, परन्तु दीनाराः सम्यक् भवेत् स्यात्। अत्र दोषमस्ति, दीनाराः। दोषमस्ति, प्रिण्टिङ्ग् दोषमस्ति। दीनाराः सम्यक् भवेत् स्यात्।
दीनाराः। बहवः प्रिण्टिङ्ग् दोषाः सन्ति, मुद्रणदोषाः सन्ति, किञ्चित् अवगाहनं कृत्वा पठितवती, सम्यक् अस्ति। अस्तु। अर्थं वक्तुं प्रयत्नं करोमि वा महोदय? आम् करोतु। एकस्मिन् दिने एकः मनुष्यः एकं पञ्जरं गृहीत्वा सुदर्शनस्य समीपम् आगच्छति। तस्य पञ्जरे एकः शुकः भवति। सः मनुष्यः सुदर्शनं प्रति वदति, स्वामिन्, भवतः विषयम् अहं श्रुतवान् अस्मि, अतः भवन्तम् उल्लासयितुम् अहम् आगतवान् अस्मि। अस्मिन् पञ्जरे एकः वाक्चतुरः अपूर्वः शुकः अस्ति। एतादृशः शुकः अन्यत्र कुत्रापि न लभ्यते। एषः अतिरमणीयाः कथा वदति। कथाश्रवणेन भवतः मनः उल्लासमयं भवति, उल्लासं प्राप्नोति भवान् इति वदति। शुकस्य मूल्यं 1000 दीनारः इति अपि सः मनुष्यः वदति। अत्र एतादृशः अन्यत्र कुत्रापि न लभ्यते। प्रयोगं किमस्ति? किं प्रयोगमस्ति? कर्तृप्रयोगं वा कर्मणि प्रयोगं? एतत् वाक्यं प्रयोगं किमस्ति? कर्मणि मध्ये अस्ति। कर्मणि प्रयोगमस्ति। कर्मणि प्रयोगमस्ति। कर्मणि प्रयोगस्य कर्तृप्रयोगरूपेण वक्तुं शक्नोति वा? एतादृशः अन्यत्र कुत्रापि न लभ्यते इति कर्मरूपेण वाक्यं स्वीयवाक्यं वदतु। कर्तरिरूपेण एतादृशः शुकः अन्यत्र कुत्रापि न द्रष्टुं शक्यते। न द्रष्टुं शक्यते, पुनः कर्मणि रूपम् अभवत् खलु? न लभते। न लभते। एतादृशः सुखः कुत्रापि न लभते। न लभते, लभते न वक्तुं शक्नुमः, किमपि अन्यरूपेण वक्तुम् आवश्यकमस्ति। एतादृशः शुकः अन्यत्र कुत्रापि न मिलति। उत्तममस्ति, सम्यक् वदति। अग्रे गच्छन्तु। अहमेव अग्रे पठामि वा? आम्, अनन्तरं अनन्तलक्ष्मी महोदय कृपया आगच्छन्तु। धन्यवादः महोदय। नमस्कारः महोदय। सुदर्शनः शुकम् अवलोकितवान्। तस्य मनोहराणि वचनानि श्रुत्वा किञ्चित् सन्तोषस्य अनुभवः जातः। विक्रयिकस्य वचने कापि अतिशयोक्तिः नास्ति इति ज्ञातम्। तत्क्षणमेव सः 1000 दीनारान् दत्वा तं शुकं क्रीतवान्। अस्तु अस्तु महोदय, धन्यवादः। किञ्चित् न्यूनं करोतु। अत्र सुदर्शनः किं कृतवान्? सुदर्शनः शुकं दृष्टवान् महोदय। शुकं स्वीकृतवान्, शुकस्य सम्भाषणं कृतवान्। किञ्चित् सम्भाषणं कृतवान्। कथं सम्भाषणं कृतवान्? एकं वा द्वे पदानि पृष्टवान्। किञ्चित् तथैव सम्यक् वदति वा न वदति इति परीक्षा कृतवान्। परीक्षा अनन्तरमेव सः धनं दत्वा द्वितीयं वदन्तु महोदय। स्वीकृतवान्। किं कृतवान्? परीक्षां कृतवान्। उत्तमं। भवन्तः प्रथमं परीक्षा कृतवान् उक्तवान्। परीक्षां कृतवान्। परीक्षा कृतवान् नास्ति, परीक्षां कृतवान्। परीक्षां कृतवान्। द्वितीयविभक्ति आवश्यकम् अत्र। अहं प्रथमवारं
प्रथमाविभक्ति उपयोगं कृतवान्, मम दोषमस्ति, क्षम्यताम्। अस्तु तदनन्तरं परीक्षां कृतवान् उक्तवान्, तत् सम्यक् अस्ति इति ज्ञातुम् आवश्यकम्। अस्तु, अस्तु किञ्चित् किञ्चित् सन्तोषस्य अनुभवः तं जातः। कं ज्ञातः जातः? धनिकं, सुदर्शन सुदर्शनं, धनिकं, सुदर्शनं धनिकं जातः। अस्तु, तदनन्तरं किं कृतवान्? तदनन्तरं सहस्रं धनं दत्त्वा दीनारं दत्त्वा तं शुकं क्रीतवान्। क्रीतवान्। अस्तु, अग्रे गच्छतु महोदय। धन्यवादः। प्रभाकर महोदय, वदतु महोदय। दत्त्वा इति किमस्ति? दकारानन्तरं, दकारकारः अनन्तरं न जानीमः, वदतु नाम महोदय। अन्यत् तकारः आवश्यकः किल भो? दत् त्वा इति, त्वा इति प्रत्ययः किल? दत् त्वा इति वक्तव्यं। तकारद्वयम् आवश्यकं। त्वा इति प्रत्ययः तकारः अस्ति, दाधातोः स्थाने दत् इति, दत् त्वा। दत्तित्वा, नाम दत्तित्वा वक्तुम् लेखने आवश्यकं। किञ्चित्, लेखने दत्तित्वा किञ्चित् वक्तुम् आवश्यकं वा? दत्त्वा इति, दत्तित्वा, दत्त्वा, दत्तत्वा, दत्तत्वा। नाम दास्थाने दत् इति दुत्ततकारं वक्तुं, प्रत्यये तकारः एकः अस्ति। दुत्ततकारं वक्तुम् आवश्यकम्। अस्तु, आम् सत्यं। दत्तत्वा, दत्तत्वा। अग्रे धन्यवादः महोदय। गच्छामः महोदय, अग्रे गच्छामः वा महोदय? सर्वेभ्यः विनतिं करोमि, किमपि दोषां कोऽपि वक्तुं चेत् चिन्ता मास्तु, न्यूनता भावं मा भवतु। वयं सर्वेभ्यः शिक्षणं स्वीकर्तुमेव अत्र आगतवन्तः। अस्मान् अदृष्टमस्ति, चन्द्रशेखर महोदय अत्र आगतवान्, अस्माकं मार्गदर्शनं करोति। सम्यक् उपयोगं कुर्वन्तु, चिन्ता मास्तु, अग्रे आगच्छन्तु। किमपि न्यूनताभावं मा भवतु। अस्तु, अस्तु महोदय, अग्रे गच्छामः वा? अग्रे गच्छामः। अनन्तलक्ष्मी महोदय आगच्छन्तु। अनन्तलक्ष्मी अभवत् खलु? लक्ष्मी अभवत्, लक्ष्मी अहं पठितवती महोदय। लक्ष्मी वसुन्धरा, लक्ष्मी वसुन्धरा। आं महोदय, नमस्काराः। नमस्कारः। प्रारम्भदिनेषु गृहस्य सर्वेषां जनानाम् अपि सुखस्य विषये प्रीतिः आसीत्, किन्तु सुदर्शनः सर्वदा सुखेन सह एव कालं नयति स्म। एवं सर्वदा सुखन्यासमग्नं तं दृष्ट्वा अन्येषां सुखस्य उपरि असूया सञ्जाता। आं महोदय। सः वाणिज्य व्यवहारादिकं पुत्राणां हस्तेषु निक्षिप्तवान्। एवं च सुखः एव तस्य सर्वस्वं जातम्। सर्वस्वं जातम्। आम् महोदय, अभवत्। एवं च सुखः एव तस्य सर्वस्वं जातम्। अस्तु, उत्तमं महोदय। एवं च सुखः एव कंटिन्यू करोमि वा महोदय? अत्र एषः परिच्छेदः, एतस्मिन् परिच्छेदे कानि कानि विषयानि सन्ति, तानि विषयानि वदतु, वक्तुम् आवश्यकं खलु? के विषयाः सन्ति? विषयाः पुल्लिङ्गशब्दमस्ति। के विषयाः सन्ति? वदन्तु महोदय। महोदय, पुनरेकवारं।
वदन्तु अत्र के भावना किमस्ति के विषयाः विवरणार्हाः सन्ति पश्यन्तु कृपया वदन्तु। महोदय एतत् सम्यक् अत्र परिच्छेदे के विषयाः सन्ति? आम्, के विषयाः विवरणार्हाः सन्ति इति वक्तुम् अत्र परिच्छेदे। आम्, परिच्छेदे अस्मिन् परिच्छेदे प्रारम्भदिने तस्य गृहे सर्वेषां जनानां तत् सुखस्य समीपे प्रीतिः भवति। अनन्तरं काले सुदर्शनः तस्य महोदय संपूर्ण समयं सुखेन व्यापयति स्म। सम्यक् वा महोदय? अनन्तरं तद्दृष्ट्वा तस्य गृहे सर्वैः जनैः असूया सञ्जाता तस्य विषये। असूया अनुभूतवन्तः तत्र एव सञ्जाता विषयस्य अर्थं वक्तुम् आवश्यकम्। सर्वैः जनैः तृतीया न भवति भगिनि। तृतीया किमर्थम्? सर्वैः जनैः असूया कर्मणि प्रयोगं यथाशक्ति कर्तृप्रयोगं कर्तुम् इच्छतु अथवा कर्मणि प्रयोगम्। अस्तु महोदय। तस्य पुत्रः सः अनन्तरं किं कृतवान्? तस्य वाणिज्यं सम्पूर्णं तस्य पुत्राणां हस्ते निक्षिप्तवान्। अनन्तरम् अहं न वक्तुं शक्नोमि महोदय। सम्पूर्ण समये सुखेन एव व्यापितवान्। अनन्तरं तस्य सम्पूर्णसमयं सुखेन सह यापितवान्। महोदय सम्पूर्णसमयं स्थाने यावत् दिनं प्रयोगं कर्तुं यावत् समयमपि सम्यक् अस्ति। यावत् समयम् अस्तु महोदय। यावत् समयम् अर्थात् किञ्चित् यावत् तावत् प्रयोगं कर्तुम् आवश्यकं खलु? न महोदय, अत्र यावत् प्रयोगं कर्तुं न शक्नुमः। यावत् नास्ति सम्पूर्णसमयं। आदिनं सः यापयति स्म। अहोरात्रमपि सम्पूर्णदिनं अहोरात्रं यावत् दिनपर्यन्तं महोदय, दिनपर्यन्तं तथैव वक्तुं शक्नोमि। अग्रे गच्छन्तु। आदिनम् इति वदामः। अत्र शुकः सर्वस्वं जातं, तस्य सर्वस्वं जातम् इत्युक्ते सर्वकालं सर्वावस्थायां सः सुखेन सह एव समयं यापयति स्म। सर्वस्वं जातम् इति, अतः सम्पूर्णरूपेण सम्पूर्णदिनं सः यापयति इति। यावत् इत्युक्ते महोदय सर्वस्वम् इत्यस्य कः अर्थः? सर्वस्वं కదండి. ఆ సుఖమే అంత వెల్త్ అంతా అదే అయిపోయిందండి. సర్వస్వం అంటే డబ్బు అవన్నీ కూడా అదే అయిపోయిందండి. సర్వం నైవేద్యం సమర్పయం అంటూ ఉంటారు. సర్వస్వము అంటారు కదా, అంటే స్వం అంటే డబ్బు, సొమ్ము. సర్వస్వం అంటే మొత్తం అంతా వెల్త్ ఏమిటి అంతా అదే అయిపోయింది అర్థం. సర్వస్వం అంటే డబ్బు అనే అర్థం ఇక్కడ. अस्तु अस्तु अस्तु, धन्यवादः महोदय। महोदय पुनरेकवारं महोदय। सर्वस्वं సర్వస్వం అంటే సర్వస్వం ఇచ్చేసాడంటే, సర్వస్వం ఇచ్చేసాడంటే కట్టుకున్న గొడ్డల మొత్తం ఆస్తి అంతా ఇచ్చేసాడంటే ఇప్పుడు సర్వస్వం అంటాం కదమ్మా. మహోదయ.
ఇప్పుడు మొత్తం అంతా అంటే మొత్తం డబ్బు అనుకోండి ఏది అది ఒక్క చిలక ఒక్కటే మొత్తం ఆయన ఆస్తి అంతా అయిపోయింది అనమాట. ఇంకేమీ లేదు. దాని మీద అంటే ఫోకస్ సర్వం అంతా అంటే ఇక్కడ మీరు ఇది చెప్పారు కదా అంతా మహోదయ. సర్వం అంటే డబ్బు అంతా మొత్తం అంతా అని అర్థం అన్నమాట. సరే, డబ్బు అంతా మొత్తం. ధన్యవాదాలు మహోదయ. అంటే సర్వస్వం సమర్పితవా అని అంటారు కర్ణుడు ఇలాంటి వాళ్ళు. ఏముంది సర్వస్వం ఇప్పుడు ఆయన దగ్గర సమయం ఉంది కదా, డబ్బంతా ఇచ్చేసాడు పిల్లలకి ఇచ్చేశాడు. అని అర్థం. సర్వస్వము సమర్పించేసాడు. సర్వస్వం సమయమేవ అస్తి, సర్వస్వం సమయం అత్ర స్వీకుర్మః. ధనం ఇక్కడ సమయం పుత్రాణం కాదండి, దత్తవాన్ ఖలు. ఇక్కడ కూడా సమయం కాదు. సర్వస్వం అంటే మొత్తం అంతా డబ్బు లేదు ఏం లేదు, మొత్తం అంతా కూడా సర్వస్వము అంటే తన పంచప్రాణాలు దీనిపైన ఉన్నట్టుగా మొత్తం అంతా కూడా డబ్బు అంతా దీనిపైన అంటే అంటే భావం మీకు అర్థమై ఉంటుంది. కానీ పర్వాలేదు సమస్య. आं महोदय, अवगतं महोदय. सर्वस्वम् इत्युक्ते सर्वम् अत्र समयं धनं कालं मनस् सर्वस्वं दत्तवान् इति. ध्यानं, सम्पूर्णध्यानं, सम्पूर्णध्यानं सर्वस्वम्. अस्तु अस्तु। अनन्तरं वसुन्धरा महोदय एव अभवत् खलु इदानीं? अग्ने एव अहं पठितवती महोदय। अस्तु अस्तु। कोऽपि अन्यः आगच्छतु पद्मजा, पद्मजा आगच्छतु। पद्मजा महोदय, वसुन्धरा वि। पद्मजा महोदय। नमस्कारः महोदय। पठतु। हरि ओम्। हरि ओम्। सर्वदा पद्मजा सर्वदा आं महोदय, अहं पठामि वा? पठन्तु कृपया। धन्यवादः। सर्वदा शुकस्य सहवासः अनुचितः इति यः कोऽपि वदति चेत् तदा शुकस्य महत्यं भवान् नैव जानाति। मम हृदयस्य चिन्तां परिहर्तुम् एषः शुकः एव समर्थः। महोदय, मम हृदयं दर्शयतु महोदय। मम हृदयं मम हृदयं मम हृदयं मम हृदयं कीदृशम् इति एषः एव सम्यक् जानाति इति सुदर्शनः उत्तरं वदति स्म। वदतु, विवरणं ददातु महोदय। सर्वदा शुकेन सह एव सर्वदा सः तस्य वसनं समुचितं नास्ति इति कोऽपि वदति चेत् तदा सः वदति शुकस्य भवान् न जानाति एतस्य महत्यं अतः एव भवान् एवं वदति। एषः एव मम चिन्तां परिहर्तुं शक्यते इति पुनः एकवारं लघु लघु वाक्येन वदतु महोदय। चिन्तां परिहर्तुं शक्यते चेत् द्वितीया भवति वा भगिनि? चिन्ता परिहर्तुं न शक्यते इति वक्तव्यः, चिन्तां परिहर्तुं न शक्नोमि न शक्नोति तत्र भवति। अपि च शुकस्य हृदयमिति शुकस्य हृदयं मम हृदयमिति नपुंसक हृदयशब्दः पुंलिङ्गे अस्ति किल, इदानीम् उक्तवन्तः किल स्वभनः हृदयः यस्य सः इति। मम हृदयम् इति मम क्षम्यतां महोदय, अहं सम्यक् न ज्ञातवती। महोदय, चन्द्रशेखर महोदय, भवान् म्यूट् मध्ये स्थितः अस्ति महोदय। చంద్రశేఖర్ మహోదయ భవతः గురుగారు మీరు అన్మ్యూట్ చేసుకోవాలి. अस्तु पद्मजा भगिनी, लघु लघु वाक्येन पुनः प्रयत्नं करोतु। लघु लघु वाक्येन। अस्तु महोदय। एवं सर्वदा सः व्यापारः सर्वदा शुकस्य समीपमेव वसति। तेन सह एव सर्वं कालं वसति स्म। तेन सह एव कालमपि कालयापनमपि करोति स्म। अतः सर्वे एतत् क्षम्यताम्, एतत् दृष्ट्वा
ते वदन्ति एतत् उचितं नास्ति, भवान् किं करोति एतत् उचितं नास्ति इति ते वदन्ति। तं श्रुत्वा सः वदति मम हृदयस्य चिन्तां मम चिन्तां परिहर्तुम् एषः शुकः एव समर्थः। तत्र तत्वाक्यमेव अस्ति, पुनः अन्यं रूपेण वदतु। तदेव प्रयत्नं करोमि। एषः शुकः एव मम चिन्तां दूरं कर्तुं शक्नोति, दूरीकर्तुं शक्यते, क्षम्यतां, दूरीकर्तुं शक्नोति, शक्नोति। मम हृदयं तदनन्तरं मम हृदयं सः एव जानाति मम हृदयं कीदृशम् अस्ति इति, सुखः एव जानाति। अन्ये केऽपि न जानन्ति, अतः सः एव मम औषधः इति सः चिन्तितवान्। मम हृदयस्य चिन्तनां दूरीकर्तुं सः एव सम्यक् औषधम् इति चिन्तितवान्। शुकः एव। अग्रे गच्छामः। अग्रे गच्छामः। वसुन्धरा महोदय। नमस्कारः महोदय। नमस्कारः। नमस्कारः। पठन्तु। तदा सुदर्शनस्य पुत्रः सत्यं तदा सुदर्शनस्य पुत्राः सत्यं तथापि संपूर्णतया रोगनिवारणं करोति चेत् तर्हि शुकः समर्थः इति वदामः। केवलं चिन्तापरिहारेण किं प्रयोजनं? तस्य तादृशी वाक्शक्तिः अस्ति किल? संपूर्णतया निवारणोपायं किमर्थं न वदति इति उक्तवन्तः। विवरणं ददातु। लघुवाक्यानि वदतु। शक्नोति वा महोदय? प्रयत्नं करोमि। उत्तमं। सुदर्शनस्य पुत्राः तस्य समीपं गतवन्तः। सत्यं ये वाक्यं सत्यम् इति वदति। तथापि संपूर्णतया रोगनिवारणं करोति चेत् शुकः समर्थः इति वदामः। विवरणं ददातु। विवरणं पुनः पठति भवती। स्वीयवाक्येन वदतु। संपूर्णरोगनिवारणं पुत्राः सुदर्शनसमीपं गच्छन्ति। पुत्राः सुदर्शनसमीपं गत्वा वदन्ति एषः शुकः संपूर्णरोगनिवारणं करोति। तर्हि यदि संपूर्णरोगनिवारणं करोति चेत् तर्हि सम्यक् अस्ति। शुकः सम्यक् अस्ति। परन्तु शुकः समर्थः इति वा न वा? शुकः समर्थः इति प्रयोजनं नास्ति। चिन्तानिवारणं। शुकः समर्थः अस्ति चेत् संपूर्णरोगनिवारणं कर्तुम् आवश्यकम्। केवलं चिन्तानिवारणं करोति चेत् किमपि प्रयोजनं नास्ति। न भवति। केवलं चिन्तानिवारणेन प्रयोजनं न भवति। तस्य तादृशी वाक्शक्तिः अस्ति किल? तस्य निवारणोपायं किमर्थं न वदति?
पूर्णनिवारणं सुखः सम्यक् वक्तुं शक्नोति। सो रोगनिवारण उपयोगं विषयमपि वक्तुं शक्नोति किल इति पृष्टवन्तः। वाक्चतुरः वाक्शक्तिः अस्ति। सम्पूर्णरोगनिवारणं वक्तुं शक्नोति वा इति पृष्टवन्तः। अस्तु ధన్యవాదः। ఇక్కడ నివారణం కిమర్థం అమ్మా ఇక్కడ ఏం జరుగుతోందంటే కథ ముందుగా గ్రూప్లో పెడుతున్నాము, ఇంటి దగ్గర చదువుకుని రమ్మంటున్నాము. కనీసం మీరు కొంచెం ప్రిపేర్ అయ్యి వస్తే కనుక కథ అంతా చదివి కథ అంతా అర్థం చేసుకుంటే కనుక ఈ సంక్షేపంగా వివరణం చెప్పడం సులభం అవుతుంది. అసలు కథే ఇంట్లో చదవకుండా ఇక్కడే చదువుదామని వస్తే కనుక తప్పులు తప్పకుండా జరుగుతాయి. తప్పులు జరుగుతాయి, కానీ ఇంట్లో చదువుకొని వస్తే కనుక కొంచెం తక్కువ తప్పులు జరుగుతాయి. వివరణ చెప్పడం కూడా, కథ మొత్తం అర్థమైతే వివరణ చెప్పడం సులభం అవుతుంది. అందుకని దయించి అందరూ కూడా కథ చదువుకుని రండి. చక్కగా మిగతా వినే వాళ్ళందరికీ, అంటే ఎవరైతే చదవలేదో లేకపోతే ఎవరికైతే అర్థం కాదో అలాంటి వాళ్ళకి మనం సహాయం చేసినట్లు అవుతుంది దానివల్ల. అందుకని చదువుకుని వద్దాం మనం. చక్కగా కథ అంతా ఇంట్లో ఒక్కసారి చదువుకుని వస్తే ఇక్కడ చాలా సులభంగా అందరికీ అర్థమవుతుంది. అందరికీ సహాయం, అందరం నేర్చుకుంటాం దానివల్ల. అస్తు. అక్కడ ప్రభాకర్ మహోదయ్ ఏం చెప్తున్నారంటే చిన్న చిన్న వాక్యాలంటే 3-4 పదాలు మించిపోకూడదు ఆ వాక్యంలో. అప్పుడు సులభంగా మనకున్నటువంటి మన మనసులో ఉన్నటువంటి భావన చెప్పగలుగుతాం మనం. అందుకని ఆ ప్రయత్నం చేద్దాం మనం. అస్తు, ధన్యవాదాः. అస్తు, అగ్రే గచ్చామः वा महोदय? బాపనాంబా మహోదయే. తాడి బాపనాంబ. హరి ఓం. ఆవిడ లేరనుకుంటా, వినిపించట్లేదు, మరి తెలీదు. అన్య కోపి శక్నోతి చేత్ కృపయా ఆగచ్చంతు. హరి ఓం. कृष्णमूर्ति महोदय पठन्तु। नमस्ते महोदय। नमस्कारः। तथापि सत्यमेव इति चिन्तयन् सुदर्शनः सुखं दृष्ट्वा चिन्तायाः शाश्वतपरिहारः कोऽपि अस्ति वा इति पृष्टवान्। आम्, अस्तु। अत्र विसर्ग उच्चारण आवश्यकं भवति महोदय। पुनः प्रयत्नं करोति वा? सत्यमेव इति चिन्तयन् सुदर्शनः सुखं दृष्ट्वा चिन्तायाः शाश्वतपरिहारः कोऽपि अस्ति वा इति पृष्टवान्। चिन्तायाः शाश्वतपरिहारः। अत्र चिन्ता, चिन्तायाः, चिन्ता इति स्त्रीलिङ्गपदमस्ति। चिन्तायाः शाश्वतपरिहारः कोऽपि अस्ति वा इति पृष्टवान्। अस्तु। पृष्टवान् महोदय, कं पृष्टवान्? कृष्णमूर्ति महोदय, कः पृष्टवान्, कं पृष्टवान्? कः पृष्टवान्? सुदर्शनं पृष्टवान् सुखं दृष्ट्वा। सुदर्शनः पृष्टवान्। कं पृष्टवान्? सुखेन। सुखं पृष्टवान्। सुखं पृष्टवान्। सुखं पृष्टवान्। किं पृष्टवान्? किं? शाश्वतपरिष्कारं कोऽपि परिहारम् अस्ति वा इति पृष्टवान्। चिन्तयाः शाश्वतपरिष्कारार्थं चिन्तायाः नास्ति, चिन्तायाः अहम् अवगतं कर्तुं न शक्नोमि। भवन्तः सर्वेभ्यः सम्पूर्णदीर्घं किमर्थं न करोति? चिन्तायाः नास्ति। अस्तु महोदय। दीर्घं दीर्घरूपेण वदतु, हर्षं हर्षरूपेण वदतु। अस्तु समये सम्यक्
अवगाहना भवति सम्यक् श्रोतुमपि सम्यक् शृण्मः। अस्तु अस्तु महोदय। ధన్యవాదాలు. ముఖ్యంగా మనలాగా నేర్చుకునే వాళ్ళము కొంచెం దీర్ఘాలుగా తీస్తూ ఉంటే కనుక, కొంచెం దీర్ఘం అంటే మరీ అంత దీర్ఘమని కాదు, కానీ ప్రస్తుతానికి మాత్రం దీర్ఘంగానే అలవాటు చేస్తే కానీ రాదు. అలవాటు చేస్తే కానీ చింతా అని అంటే గాని, కొంచెం మనకు వచ్చిన తర్వాత చింతాయాహ అనొచ్చును, కానీ ప్రారంభంలో మాత్రం చింతా అన్నదాన్ని కొంచెం దీర్ఘంగా చింతాయాహ అని చదివితే బాగుంటుంది, మనకి బాగుంటుంది, వినే అందరికి కూడా అది ఒక ఏమంటారు పాఠంలాగా ఉంటుంది అందరికీ కూడాను. అస్తు, ధన్యవాదः. అగ్రే గచ్చామः वा महोदय? आम् आम्, अत्र कोऽपि शक्नोति वा? कृपया हस्तम् उन्नयतु। दर्शितवान् पुनः? आम्, नास्ति। आम्, शारदा महोदय। अस्तु, शारदा महोदय आगच्छतु। ननु भोः पञ्जरस्थाः स्वतन्त्रजनानां भीतिः परिहर्तुं शक्नुवन्ति इति भवान् भावयति वा? भवतः भयं चिन्ता च परिहर्तुम् उपायं केवलं वक्तुं शक्नोमि। भीतिः इति प्रथमा नास्ति भगिनि, भीतिः इति प्रथमा नास्ति। भीतिः परिहर्तुमिति भवति वा वाक्ये? पश्यतु एकवारं। भीतिं परिहर्तुं शक्नुवन्ति। वदन्ति असकृत् गृहे एकवारं पठित्वा आगच्छन् तर्हि अतीव उत्तमं शोभनं भवति। किञ्चित् अवधानं ददातु तत्र। शारदा महोदय पठन्तु महोदय, प्रारम्भतः पठन्तु महोदय, शारदा महोदय। अनुभोः महोदय महोदय इति वदति, पठन्तु इति वदति। क्रियापदमपि पठतु इति वदतु, अथवा महोदयाः पठन्तु इति वदतु। नाम कर्ता एकवचने क्रियापदं बहुवचने असकृत् वदति, किञ्चित् अवधानं ददातु। क्षम्यतां महोदय, क्षम्यताम्। वयमपि तथैव अस्ति, चिन्ता मास्तु। भवान् वदतु, किञ्चित् अवधानं। महोदयाः पठन्तु। पञ्जरस्थाः स्वतन्त्रजनानां भीतिं परिहर्तुं शक्नुवन्ति इति भवान् भावयति वा? भवतः भयं चिन्ता च परिहर्तुम् उपायं केवलं वक्तुं शक्नोमि। भवतः जीवनं केवलं स्वार्थसाधनाय मास्तु, परार्थमपि जीवामि इति अभ्यासं करोतु, तदा चिन्ता परिहृता भवति इति उक्तवान् शुकः। तदारभ्य सुदर्शनं दरिद्राणां कृते सुदर्शनः किञ्चित् दरिद्राणां कृते किञ्चित् साहाय्यं कर्तुम् आरब्धवान्। तेन जनानां समूहे तस्य कीर्तिः वर्धते स्म, तेन च तस्य मनसः उत्साहः अपि जायते स्म। विवरणं उत्साहः किमुक्तवती भगिनी? उत्साहः विवरणं महोदय। अहम् अपि पञ्जरस्थाः भवति। भवतु चिन्तायां परिहारार्थम् उपायं एकं वक्तुं शक्नोमि। भवतः जीवं सर्वकालं स्वार्थं कार्यं कर्तुं मग्नः अस्ति। इदानीं दरिद्राणां सहायं कर्तुं प्रयत्नं करोति वा? तस्य चिन्ता दूरीकृतं भवति। पुनरेकवारं वदतु, चिन्ता दूरीकृतं वा? चिन्ता
चिन्ता चिन्ता इति स्त्रीलिङ्गे एकवचने किल भगिनि? अहं वदामि दूरीकृतं चिन्ता दूरीकृतम् इति वदामः वा? किञ्चित् परिष्करोतु। दूरीकृता दूरीकृता विशेषण विशेष सारूप्यं लिंगवचन विभक्ति सारूप्यम् आवश्यकं खलु विशेषण विशेष अस्तु अस्तु अत्र अहं पुनरेकवारं वक्तुमिच्छामि। तत्र सुदर्शनस्य चिन्ता परिष्कारम् अत्र आवश्यकम्। अतः एव शुकं पृच्छन्ति परिष्कारं कर्तुं शक्नोति वा इति। सः वदति ननु भोः किमर्थं नास्ति, आं कर्तुं शक्नोमि, अहं पञ्जरस्थाः अस्मि चेदपि अहं भवतः चिन्तां परिहारं कर्तुं शक्नोमि। चिन्तापरिहारं कथं भवति? भवान् परार्धे जीवनं करोतु। परार्धे जीवनं करोति चेत् चिन्तापरिहारं भवति इति। परिहारः पुंलिङ्गशब्दः किल भो? परिहारः चिन्तायाः परिहारः भवति इति शुकः वदति। परन्तु एकं विषयमस्ति अत्र विषयः पुल्लिङ्गं वा विषयः एकः विषयः अस्ति अत्र एकः विषयः अस्ति। सुखः वदति अहं पञ्जरे अस्मि, भवान् चिन्तयति पञ्जरे स्थित्वा अपि अहम् परिहर्तुं शक्नोति इति चिन्तति वा इति वदति। अर्थात् किं भीतिं परिहर्तुं शक्नुवन्ति इति भवान् भावयति वा? पञ्जरस्थानां भीतिः परिहर्तुं అంటే వాట్ ఈస్ ది తస్య విషయ ఉద్దేశం किमस्ति सुखस्य उद्देश्यं किमस्ति? अत्र धनिकः पञ्जरस्थः इव जीवन्ति, परोपकारं न करोति। सः अपि पञ्जरस्थः इव जीवन्ति इति अर्थम् इति अहं मन्ये। चन्द्रशेखर महोदय। बहिः गत्वा कार्यं करोतु, तदपि लोककल्याणकार्यं करोतु इति वदति। किमपि पृच्छति वा आनन्द महोदय? आम्, अत्र पञ्जरस्थाः स्वतन्त्रजनानां भीतिः परिहर्तुम् इति वाक्यमस्ति। अत्र पञ्जरस्थाः इत्युक्ते अत्र धनिकः एव पञ्जरे निवसति। अतः भवान् पञ्जरे निवसति, भवान् पञ्जरतः बहिः आगच्छन्तु। भवान् चेत् पुनः आगच्छन्तु इति वदति। आगच्छतु, भवान् आगच्छतु। एकवचने वदति आगच्छन्तु, मम बहुवचने प्रीतिः भवतः। गौरवरूपेण भोजनार्थम् आगच्छन्ति इति गृहम् एकमेव न आह्वयति। व्याकरणरूपेण न वदतु, गौरवरूपेण वदतु। तर्हि कर्तृपदमपि गौरवेण वदतु भोः। सत्यं महोदय। अस्तु, अत्र भवान् पञ्जरस्थः, अत एव भवन्तः दुःखकारणं दुःखं भवान् प्राप्नोति। भवान् दुःखम् अनुभवति। भवान् पञ्जरतः बहिः आगत्य परोपकारं करोतु, तदा भवतः दुःखम् अपहरति। यथा ते वदन्ति लघुवाक्येन वदतु, बहिरागच्छतु, उपकारं करोतु, तथा गत्वा इति न अनुक्त्वा पञ्जरतः बहिः आगच्छतु, परोपकारं करोतु।
करोतु तथा वाक्यद्वयाన్ని वदतु बृहद्वाक्यं निष्कास बृहद्वाक्यं सरलं भवान् उक्तवान् किल द्वित्वपदैरेव वदतु वाक्यम् इति आम् आगच्छति समापयतु पुनः अन्यत् क्रियापदं वदतु परिहारं करोतु परिहारं भवति इति परिहारं भवति न परिहारः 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 भवति इति शुकः उक्तवान्। अत्र महोदय चन्द्रशेखर महोदय अग्रे किमपि विवरणं दातुम् आवश्यकं वा इति मम प्रश्नः। अर्थात् अत्र एतत्तु पृथक् नास्ति, अधिकानि वाक्यानि सन्ति खलु अत्र। अत्र किञ्चित् ननु भोः इत्युक्ते अवश्यं परिष्कारः किं महोदय? ननुभोः अर्थात् सम्यक् अर्थं किमस्ति? ननु इत्युक्ते अवश्यं ननुभोः किं प्रयोगमस्ति? नाम किल इत्यर्थे कदाचित् भवति, बहुवर्थाः भवन्ति अव्ययानां। कदा भीतिं परिहर्तुं शक्नुवन्ति किल इत्यर्थे भोः पञ्जरस्थाः स्वतन्त्रजनानां भीतिं परिहर्तुम् इति वा? किञ्चित् पश्यतु आनन्द महोदय, पञ्जरस्थाः स्वतन्त्रजनानां भीतिं परिहर्तुं किमर्थं పరిహారయితం భవేత్ అంటే పరిహరించుటకు అంటే పరిహరించి చేయుటకు తప్ప స్వయం చేత పరిహర్తుం నమ పంజరస్థాః జనాః किं भवतु किं वा अत्र कथमपि अनन्तरं किं वदति शक्नुवन्ति तर्हि पंजरस्थाः स्वतन्त्रजनानां भीतिं परिहर्तुं शक्नुवन्ति इति भवान् भावयति वा? वदतु भो, किमपि विवक्षुः अस्ति भवान्? మహోదయ మీ దగ్గర కొంచెం శబ్దం వస్తుంది చంద్రశేఖర్. అదేనండి పక్కన ఇదే గణపతి ఉత్సవాలు తలుపు. अस्तु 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 महोदय, चिन्ता नास्ति। अस्तु अग्रे गच्छामः वा? लक्ष्मी वसुन्धरा महोदय समयमस्ति वा? समयः इति वदन्तु, समयः अस्ति वा इति वदन्तु। एवं महोदय अहं काचन सूचनां कर्तुम् इच्छामि। आं महोदय वदन्तु। नाम चन्दमामापेक्षया पञ्चतन्त्रकथाः चेत् अतीव उत्तमाः भवन्ति, श्लोकाः सरलश्लोकाः भवन्ति, सम्भाषणरीतिः सम्भाषणवाक्यानि बहूनि भवन्ति तत्र। अखिल महोदय, प्रभाकर महोदय, पंचतंत्रं भवद्भिः अधीतं वा? पश्यामि अन्तर्जालमाध्यमे अस्ति वा इति सरलश्लोकाः भवन्ति, सम्भाषणवाक्यानि बहूनि भवन्ति, अतीव सरलवाक्यानि, बृहत् वाक्यानि न भवन्ति, अतीव आनन्दः भवति। अपि च पञ्चतन्त्रं विश्वप्रसिद्धं भवन्तः जानन्ति। अहं जानामि, परन्तु अहं न दृष्टवान्, तत्कारणेन पश्यन्तु। नाम संस्कृतं सरलम् इति कथनापेक्षया पञ्चतन्त्रं पठन्तु, संस्कृतस्य सारल्यम् अनुभवन्तु भवन्तः। सम्यक् एव महोदय। उत्तमश्लोकाः भवन्तु, उत्तमश्लोकाः नाम भवन्तः जानन्ति, श्लोकाः विष्णुशर्मणा स्वीकृताः न रचिताः, तत्तत् कविभ्यः अनेकेभ्यः कविभ्यः स्वीकृत्य अत्र स्थापितवान्, कथामेव केवलं सः कृतवान्। अतः उत्तमकथाः, आलोचना विधानमपि समीचीनं भवति, चिन्तयन्तु कृपया। सम्यक् एव महोदय, सम्यक् कृतवान्। प्रभाकरराव महोदय किञ्चित् सामाजिकरूपेण చందమామ ప్రథమం కించిత్ అంటే వాక్యాలు మీకు ఉండండి, సంభాషణ దీంట్లో ఉండదు మీకు. దాంట్లో పంచతంత్రంలో అశోహమో ఎద్దో సంభాషణ చిన్న చిన్న వాక్యాలతోటి, ఒకప్పుడు ఒకే పదం ఏవం వా ఇంతే.
యు ఫీల్ ఇట్, మీరు చదవండి, అది అనుభవించండి, అనుభవించి మీరు నచ్చితే మీకు దీంట్లో పెట్టండి. सम्यक् अहं जाना अहं सम्पूर्ण अङ्गीकारं करोमि तदेव सम्यक् एव అంటే అది परन्तु విశ్వప్రసిద్ధం కాకపోయినా పంచతంత్రం अन्तर्जालमाध्यमे दर्शयामि अन्तर्जालम् अस्ति वा इति पश्यामि अन्तर्जालमाध्यमे పంచతంత్ర కథ అస్తి వా ఇది ఉంటుందండి, లేకపోతే చాలా మంది ఉంటుంది. ఎవరు పెట్టినా ఒక్కొక్క పేజీ పెట్టినా పెట్టేయచ్చు. చాలా మంది ఉంటుంది. పంచతంత్రం లేని వాళ్ళు చదువు ఉండదు, ఆన్లైన్ లో మీకు లేకుండా ఉండదండి. ప్రభాకర్ రావు మహోదయ్ చూద్దాం. ఉత్తమ సంభాషణలు ఉంటాయండి దాంట్లో. సింహం ఎలా అన్నదో, ఏనుగు తదర గజ తదర వృషభ కిం వదతి, సాక్షాత్ సంభాషణ వాక్యాన్ని, అతీవ సరళ సరళ వాక్యాన్ని, పదద్వయేన పదత్రయేన ఏవ వాక్యం భవతి కిల, ఆలోచన విధానమపి అతీవ సమ్యక్ భవతి కిల. ప్రభాకర్ మహోదయ महोदय एक చింతయామः చింతయామः చింతా నాస్తి. अत्र एकवारम् आनन्द महोदय अत्र एकं द्वित्रान् अंशान् अत्र यथा गतवारं उक्तवन्तः, अत्र गत्वा इति पदमस्ति किल? आं महोदय। तत्र धातुः कः? गम्। वदतु, उत्तमं भगिनी। गम् धातुः प्रत्ययः कः प्रत्ययः? त्वा प्रत्ययः। तर्हि किं रूपं भवति? नाम गम्त्वा इति वदामः वा? गत्वा। नाम कः तत्र परिणामः कः जातः तत्र? न जानीमः महोदय। अरे गम्त्वा इति किं न जानामि, सूत्रमहं न पृच्छामि। धातुः गम् इति जानन्ति, त्वा इति प्रत्ययः। आं महोदय। चेत् रूपं सिद्धरूपं किं भवति? गत्वा। गत्वा भवति चेत् कः तत्र विशेषः? मकारः नास्ति। मकारस्य लोपः। लोपः तत् जानन्तु। ज्ञातवन्तो वा? महोदय कारणं किम्? तदेव तत् प्रत्यये त्वा प्रत्यये ककारः अस्ति किल, त्वा प्रत्ययः किल। प्रत्ययः कः? त्वा इति प्रत्ययः। ककारः तत्र अनुबन्धः कित् इति वदामः। ककारः इत् अस्ति प्रत्यये। ककारः इत्यनेन कित् प्रत्यये परे मकारस्यैव लोपः न, अनुनासिकस्य लोपः। पश्यन्तु, स्तवान् इति वदामः, गतवान् इत्यपि प्रत्ययः, तत्रापि कः प्रत्ययः? तवतु प्रत्ययः। तवतु न, तवतु तत्रापि कित् अस्ति, तत्रापि अनुनासिकलोपः गतवान्। अनन्तरं क्तिन् प्रत्ययः, क्तिन् तत्रापि ककारः कित् अस्ति, अत एव गम्तिः गतिः इत्येव वदामः। कृतवन्तो वा? किं प्रत्यय योजते योजने नाम योजने कित् प्रत्ययः नाम त्वा प्रत्ययः, क्तिन् प्रत्ययः, तवतु प्रत्ययः। एवं प्रत्यये ककारः अनुबन्धरूपेण अस्ति तर्हि धातौ विद्यमानस्य अनुनासिकस्य लोपः भवति। नम् धातुं वदतु, नम् धातुं वदतु आनन्द महोदय। नत्वा, नतवान्। किन् प्रत्ययोजनेन किन् तत्र गतिः इति उक्तवन्तः किल, गम् धातोः किन् प्रत्ययोजने गतिः इति उक्तवन्तः किल। नम् धातोः नतिः वदतु। नतवान् नतः। ज्ञातवन्तो वा? तत् लिङ्गानन्तरम् अनन्तरं पश्यामः। अनुनासिकस्य लोपः नाम कित् प्रत्ययः। इदानीं हन् धातुं वदन्तु। हन् स्त्रीलिङ्गरूपं वा पुंलिङ्गं वा एकरूपं वदतु। लिङ्गविषयात् नैव क्रियते नम हन्त्वा नकार अनुनासिकस्य लोपः। हत्वा तप्रत्ययः हतः हतवान्। ज्ञातवन्तो वा? इदानीं मन् धातुः अस्ति। मन्
तत्रापि अनुनासिकः इत्युक्ते नकारः अस्ति। वदन्तु। मन् मतः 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 मतवान् मत्वा अन्ते मतः मतवान् मत्वा मतिः इत्यपि। धन्यवादः महोदय, सम्यक् अवगतम् अभवत्। महोदय अनुनासिकस्य लोपः, मकारस्य नकारस्य लोपः इति न वदन्तु, अनुनासिकस्य लोपः। अनुनासिकस्य लोपः कदा भवति? प्रचये ककारः इत्संज्ञारूपेण भवति तर्हि क्त्वा प्रत्ययः, क्तौतु प्रत्ययः, क्तौतु प्रत्ययः, क्तप्रत्ययः, क्तिन् प्रत्ययः, एते चत्वारः प्रत्ययाः किताः भवन्ति। कित् ककारः इत् अस्ति। इदानीं प्रत्ययचतुष्टयं वदन्तु। क्त्वा प्रत्ययः वदतु। क्त्वा प्रत्ययः, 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 क्तवतु प्रत्ययः, तवतु प्रत्ययः, तवतु न क्तवतु ककारसहितं वक्तव्यं। तवतु क्ता कृतिन् तवा तवतु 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 न तवतु क्तवतु ककारमारभ्य वक्तुम् आवश्यकम्। तवतु यं धातोः वदन्तु। यम् यं यतः यतवान् यतिः यतिः क्तिन् प्रत्यये यतिः। इदानीं रम् धातोः वदन्तु। रतः रतिः रतिः रतवान् रत्वा रन्त्वा इति किञ्चित् भवति। तत्र तु किञ्चित् भेदः भवति। रन्त्वा इति भवति, रत्वा इति त्वाप्रत्ययोजनेन किञ्चित् भेदः। किमर्थं रत्वा भवति? तत्र कोऽपि विशेषः नाम अस्मदीय पूर्वजाः तथा नाम सर्वाणि रूपाणि एकविधेन न भवन्ति किल भोः। पश्यतु, भवान् जानाति शान्तवा इति वदामः। शमधातुः किं वदामः? त्वाप्रत्ययोजने शान्त्वा। एवं शान्तः, पश्यतु, शान्तः दान्तः एवं वदामः किल। वदामः यानि रूपाणि। उत्तमं। त्वा लिखितवान्, कः लिखितवान्? उत्तमं। क्तवा, क्तः, क्तवतु, क्तिन् प्रत्ययमपि लिखतु। क्तिन् क्तिन् क्तिन्। इदानीं ककारं अनुबन्धं ककारं त्यक्त्वा लिखतु। क्त्वा इज इक्वल टु ककार लोपस्य अनन्तरं त्वा। अत्र क्तः इत्यस्य तः ता इति प्रातिपदिकं लिखन्तु। अनन्तरं तः ता तम् इति लिङ्गत्रये अनन्तरं वक्तुं शक्नुवन्ति। तावत्पर्यन्तमेव लिखन्तु। अनन्तरं तवत् प्रत्यये तवत् क्तवतु प्रत्यये तवत् क्तिन् प्रत्यये ति प्रत्ययः। इदानीं धातून् पश्यन्तु। मकारान्तधातून् अथवा नकारान्तधातून् स्वीकृत्य नाम अनुनासिकः नकारः अथवा मकारः अनुनासिकवर्णश्चेत् नाम किल। प्रायः धातोः अनन्तरं नकारः दृश्यते अथवा मकारः अधिकतया दृश्यते। कदाचित् नकारोपि दृश्यते। प्रायः धातोः अन्ते मकारः श्रूयते। पश्यन्तु इदानीं यम्। इदानीं मकारान्तधातुं एकं वदतु आनन्द महोदय। गम यम रम नम शम शम। इदानीम् उत्तमं वदतु। तत्र शम धातोः केचन धातवः सन्ति। शान्तः, शान्तवान्, किञ्चित् इतोपि अत्र केचन केभ्यश्चित् धातुभ्यः किञ्चित् भेदः भवति। यानि समानानि रूपाणि भवन्ति तानेव प्रथमं स्वीकुर्वन्तु। यत्र भेदः भवति तान् सर्वान् धातूनपि अनन्तरं पश्यामः। अस्तु वा? अस्तु महोदय। रूपस्तु ज्ञायते। रूपं तु भवन्तः जानन्ति। रूपम् एवं रूपं भवति इति जानन्ति किल। सिद्धरूपं जानन्ति। अत्र किञ्चित् पश्यन्तु।
परिहृता is भवतः मध्ये तवत् इति तिष्ठति तवत् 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 स्थाने ककारः गच्छति उकारोप अन्ते विद्यमानः उकारोपि अनुबन्धरूपेण गच्छति तवत् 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 उत्तमं तवत् ये तवत् एव स्त्रीलिङ्गे तवती भवति नपुंसकलिङ्गे तवत् भवति पुंलिङ्गे तवान् भवति गतवान् गतवती गतवत् म तवान् म तवति तवत् एवमेव किञ्चित् अभ्यासं कुर्वन्तु सुखं भवति नाम सूत्राणि अनन्तरं जानन्तु समयः अस्ति वा समयः अभवत् अभवत् महोदय समापनं कुर्मः आनन्द महोदय परिहृता is तवत् ता प्रत्यय स्त्रीलिङ्ग नो तवती इति भवति अनन्तरं तकारस्य अनन्तरम् ईकारः आगच्छति सूत्रं जानन्तरे उगितस्य इति किञ्चित् सूत्रं तद् विशेषान् अहम् अनन्तरं वदामि इदानीं तु सिद्धरूपाणि किञ्चित् जानन्तु अनन्तरं तेषां प्रक्रिया कथम् इति अनन्तरं जानन्तु अस्तु वा अस्तु महोदय अस्तु अद्यतन वर्गः तु अति सम्यक् अभवत् महोदयस्य चन्द्रशेखर महोदयस्य ज्ञानदानेन अत्यंत सुखकरम् अत्यंत आनन्दकरम् अत्यंत ज्ञानदायकम् अपि अभवत् चन्द्रशेखर महोदयं पुनः पुनः प्रणमामि अस्तु अत्र चन्दमामायाः कथापठनम् अग्रे पठनं कुर्मः किन्तु अत्र यथा चन्द्रशेखर महोदयः मार्गदर्शनं कृतवान् तथैव नीतिचन्द्रिका वा अस्माकं संस्कृतकथां स्वीकर्तुं प्रयत्नम् अवश्यं कुर्मः एवमेव कोऽपि गृहे वा कुत्रापि PDF फैल् वा पश्यति चेत् कृपया समूहे स्थापयन्तु वयं उपयोगं कुर्मः उपयोगं कृत्वा अग्रे अस्मिन् विक्रमबेतालकथायाः समाप्तानन्तरं नूतन पुनरेकवारं वदतु समाप्तानन्तरं समाप्त इति तप्रच्छान्तं भूतकाले वदति कर्मणि प्रयोगे समाप्त अनन्तरं तेलुगु प्रभावः इति मन्ये समापन अनन्तरं समाप्तेः अनन्तरम् अथवा षष्ठी समाप्तेः अनन्तरं समापनानन्तरं समाप्तेः अनन्तरम् अथवा समाप्त्यनन्तरं समाप्त्यानन्तरं वा महोदय समाप्ति अनन्तरं यणादेशे समाप्त्यनन्तरं समाप्तया दीर्घः किम् अनन्तरम् इति भवति आनन्तरम् इति न भवति किल వ్యవహారే శక్తియా అంటూ ఉంటారు ఇది భక్తియా అన్నట్టుగా తమాషగా సమాప్తి అనంతరం అథవా సమాప్తేః అనంతరం ఇది పృథక్ వదతు భోः సమాప్తేః అనంతరం అథవా సమాపన అనంతరం సమాపనం ల్యుట్పరిచ్యాంతం పఠనానంతరం లేఖనానంతరం దర్శనానంతరం సమాపన అనంతరం अस्तु समापनानन्तरम् अत्र नूतनकथानां पठनम् अवश्यं कुर्मः किञ्चित् साहाय्यं कुर्वन्तु सर्वे मिलित्वा परस्परसाहाय्यं कृत्वा वयम् अग्रे कथापठनकार्यक्रमम् अग्रे वयं नयामः इति उक्त्वा अहं स्वस्ति वाक्यान् वदामि प्रभाकरराव महोदय किमपि वक्तुम् इच्छन्ति वा सम्यक् अस्ति अद्य कार्यक्रमः सम्यक् अभवत् तथा यदा अहं चिन्तितवान् तथा अभवत् अद्य सम्यक् अस्ति कुरु महोदयं चन्द्रशेखर महोदयं प्रणमामि नमस्कारः महोदय भवतः अनुग्रहेण आशिषः एव वाञ्छामि न तु प्रणामः भोः वस्तुतः अहम् एकमासः रूपेण न्यूनः अहं वयसः अथापि भवन्तः ज्ञानेन अहं जानामि भवतां विषयम् आशिषः केवलम् अहं स्वीकरोमि शारदा माता वा अथवा भवन्तः वा
अथवा इतरेपि कदाचित् तावत्पर्यन्तं। अस्तु, नमस्कारः महोदय, धन्यवादः अग्रे सर्वेषां गच्छामः। सर्वेषाम् अत्र संस्कृत उत्साहिनानां प्रति पुनरेकवारं धन्यवादान् व्याहरामि। अस्माकं संस्कृत सम्भाषणाभ्यासं ज्ञान अभिवृद्धिप्रयत्नमपि अग्रे अग्रे गच्छेयुः इति भगवन्तं प्रार्थयामि। प्रयत्नम् इति नपुंसङ्गे किमर्थं वदति भोः प्रथमायां? प्रयत्नः यत्नः। यत्नः अथवा यतनम् इत्युक्ते युक्प्रत्यान्तं यतनं प्रयत्नम् इति वक्तुं शक्नोति। प्रयत्नं, प्रयत्नः, प्रयत्नशब्दः यत्नः, प्रश्नः, यत्नः। केवलं न इति प्रचय अन्ते भवति। प्रश्नः, प्रयत्नः, एवं प्रयत्नः कुर्मः। अस्तु, धन्यवादः। षष्टिवाक्यान् उक्त्वा अद्यतनवर्गस्य समापनं कुर्मः। अस्तु, स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः। पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितः। ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु। पुत्रिणः सन्तु पौत्रिणः। अधनाः सधनाः सन्तु। जीवन्तु शरदां शतम्। सत्यं वद, धर्मं चर, स्वाध्यायान्मा प्रमदः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते। पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु, अहं वेङ्कटनारायण महोदय धन्यवादः। वेङ्कटनारायण अस्माकं महोदयं धन्यवादं व्याहरामि। आम् अस्तु, जनगणमन डाक्टर् बाबू महोदयं प्रार्थयामि। जनगणमन गायतु। सर्वेषां प्रति प्रार्थनां करोमि, कृपया उत्तिष्ठन्तु। अस्तु, धन्यवादः। जनगणमन अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंध गुजरात मराठा द्राविड विंध्य हिमाचल यमुना गंगा उच्छल जलधितरंगा। तव शुभ नामे जागे, तव शुभ आशीष मागे। गाहे तव जय गाथा। जनगण मंगलदायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे जय हिंद। जय हिंद। जय श्री राम। जय श्री राम। स्वस्ति। जय श्री राम।